उपासनं करिष्ये महां भवाय देवाय नमः देवाय नमः ईशानाय देवाय नमः देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महदों देवाय नमः भवन देवं दर्पयामि सर्वं देवं दर्पयामि ईशानं देवं दर्पयामि भवनं देवं दर्पयामि रुद्रं देवं दर्पयामि रुद्रं देवं दर्पयामि भीमं देवं दर्पयामि महान्तं देवं दर्पयामि दर्पयित्वा भूहि बलसमायुक्तं नागवल्ली दलियुतं पूर्णचूर्ण संयुक्तं तां धौलं प्रतिगृह्यता शिवाय स्वाहेति फलवर्गाणि च निवेद्य आचमनीयं मुखवाहन ताम्बूलं च समर्प्य योपां पुष्पं वेद भवान् प्रजावान् प्रसमान् भवति रमावापां पुष्पोऽवान् प्रजावान् प्रसमान् भवति एवं वेद उपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनो आयतनवान् भवति वायुर्वा अपामायतनो आयतनवान् भवति तपन्नपामायतनो आयतनवान् भवति रमा वा अपामायतनो आयतनवान् भवति नक्षत्राणि वा अपामायतनो आयतनवान् भवति पर्जन्यो वा अपामायतनो आयतनवान् भवति संवत्सरो वा अपामायतनो आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति वै संवत्सरस्यायतनो आयतनवान् भवति एवं वेद आपसनादं प्रतिष्ठितां वेद